श्रीगुरुभ्यो नमः. शिवाय तिरुचित्रम्बलं. श्रीमात्रे नमः. मूकपञ्चशती कटाक्षशतकं 7வது भागम्. आश्चर्यमम्ब मदनाभ्युदयावलम्बः कामाक्षि चञ्चलनिरीक्षणविभ्रमस्ते धैर्यं विधूय तनुते हृदि रागबन्धं शम्भोः तदेव विपरीततया मुनीनाम्. जन्तोः सकृत्प्रणमतो जगदीड्यताञ्च तेजस्विताञ्च निशिताञ्च मतिं सभायां कामाक्षिमाक्षिकझरीमिव वैखरीञ्च लक्ष्मीञ्च पक्ष्मलयति क्षणवीक्षणन्ते. कादम्बिनी किमयतेन जलानुषङ्गं भृङ्गावली किमुररीकुरुतेन पद्मं किं वा कलिन्दतनया सहतेन गङ्गां कामाक्षि निश्चयपदं न तवाक्षि लक्ष्मीः. काकोलपावकतृणीकरणेऽपि दक्षः कामाक्षि बालकसुधाकरशेखरस्य अत्यन्तशीतलतमोऽप्यनुपारतन्ते चित्तं विमोहयति चित्रमयं कटाक्षः. कार्पण्यपूरपरिवर्धितमम्ब मोहकन्दोद्गतं भवमयं विषपादपं मे तुङ्गं छिनत्तु तुहिनाद्रिसुते भवत्याः काञ्चीपुरेश्वरि कटाक्षकुठारधारा. कामाक्षि घोरभवरोगचिकित्सनार्थम् अभ्यर्थ्य देशिककटाक्षभिषक्प्रसादात् तत्रापि देवि लभते सुकृती कदाचित् अत्यन्तदुर्लभमपाङ्गमहौषधन्ते. कामाक्षि देशिककृपाङ्कुरमाश्रयन्तो नानातपोनियमनाशितपाशबन्धाः वासालयं तव कटाक्षममुं महान्तः लब्ध्वा सुखं समधियो विचरन्ति लोके. साकूतसंलपितसंभृतमुग्धहासं व्रीडानुरागसहचारि विलोकनन्ते कामाक्षि कामपरिपन्थिनि मारवीर साम्राज्यविभ्रमदशां सफलीकरोति. कामाक्षि विभ्रमबलैकनिधिर्विधाय भ्रूवल्लिचापकुटिलीकृतिमेव चित्रं स्वाधीनतां तव निनाय शशाङ्कमौलेः अङ्गार्धराज्य सुखलाभम् अपाङ्गवीरः. कामाङ्कुरैकनिलयः तव दृष्टिपातः कामाक्षि भक्तमनसां प्रददाति कामान् रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनाम्. श्रीमात्रे नमः. शिवाय तिरुचित्रम्बलम्.